ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಉಭೌ ಮಾರ್ಗೌ. ಅಂಗಾರः ಜುನಾಗಢದೇಶस्य ರಾಜಾ. सः मृगया प्रियः. तदा तदा मृगयार्थं गत्वा सः बहून् प्राणिनः मारयति स्म. स्वस्य लक्ष्यवेधिताविषये सन्तोषम् अनुभवति स्म च. एवं कदाचित् मृगयायै गतः सः वेगेन अश्वं चालयन् सहचरेभ्यः पृथक् जातः. मृगयायां तेन बहवः शशाः मारिताः. तान् सः अश्वस्य पुच्छे अबध्नात्. अन्ते श्रान्तः सः ततः प्रतिप्रस्थितवान्. किन्तु प्रतिगमनमार्गः तेन न ज्ञातः. इतस्ततः पश्यन् मन्दम् अश्वं चालयन् गच्छन् आसीत् सः. तावता वृक्षस्य मूले उपविष्टः ध्यानमग्नः कश्चन सन्यासी तेन दृष्टः. राजा तत्समीपं गत्वा तं प्रणम्य अवदत्, आर्य, राजधानीं प्रति गमनाय मार्गः न ज्ञायते मया. अहं मार्गभ्रष्टः अस्मि. कृपया मार्गः दर्श्यताम् इति. सन्यासी अश्वस्य लाङ्गूले बद्धान् शशान् दृष्ट्वा एव ज्ञातवान् यत् राज्ञः प्रवृत्तिः कीदृशी स्यात् इति. सः राजानम् अवदत्, अहं तु उभौ एव मार्गौ जानामि, न अन्यं कमपि इति. तौ कौ मार्गौ? राजा सकुतूहलम् अपृच्छत्. तदा सन्यासी अवदत्, प्राणिवधकर्ता नरकं याति, दयाशीलः जनः स्वर्गे विराजते. एतौ उभौ एव मार्गौ जानामि अहम्. अन्येषां मार्गाणां विषये आस्था नास्ति मम इति. एतस्य श्रवणात् राजा लज्जितः अभवत्. स्वस्य अविवेकता तेन अवगता. सः सन्यासिनः चरणौ गृहीत्वा क्षमाम् अयाचत्. इतः परम् अहं प्राणिवधं न करिष्यामि इति प्रतिज्ञातं तेन.